द्वादश ज्योतिर्लिंग स्तोत्र। ଏହି ମଳ ମାସରେ ପ୍ରତ୍ୟେକ ଦିନ ଦ୍ୱାଦଶ ଜ୍ୟୋତିର୍ଲିଙ୍ଗ ସ୍ତୋତ୍ର ପାଠ କଲେ ଅଥବା ଶ୍ରବଣ କଲେ ଭଗବାନ ଶିବଙ୍କର କୃପା ପ୍ରାପ୍ତ ହୁଏ ଏବଂ ସମସ୍ତ ପାପ ଓ ଦୁଃଖ ଦୂର ହୋଇଥାଏ। ଏହା ଆଧ୍ୟାତ୍ମିକ ଶାନ୍ତି, ସକାରାତ୍ମକ ଶକ୍ତି ଏବଂ ମାନସିକ ସ୍ଥିରତା ପ୍ରଦାନ କରିଥାଏ। ମନରୁ ଭୟ, ଚିନ୍ତା ଏବଂ ନକାରାତ୍ମକ ଚିନ୍ତାଧାରା ଦୂର ହୋଇଥାଏ। ଭକ୍ତଙ୍କର ସମସ୍ତ ମନସ୍କାମନା ପୂର୍ଣ୍ଣ ହୁଏ ଏବଂ ଜୀବନରେ ସୁଖ, ସମୃଦ୍ଧି ଓ ସ୍ୱାସ୍ଥ୍ୟ ଲାଭ ହୁଏ। ଏହି ଜ୍ୟୋତିର୍ଲିଙ୍ଗଙ୍କର ନାମ ସ୍ମରଣ କରିବା ମାତ୍ରେ ହିଁ ବ୍ୟକ୍ତି ମୋକ୍ଷ ଆଡ଼କୁ ଅଗ୍ରସର ହୋଇଥାଏ। ଦ୍ୱାଦଶ ଜ୍ୟୋତିର୍ଲିଙ୍ଗ ସ୍ତୋତ୍ର। ସୌରାଷ୍ଟ୍ରଦେଶେ ବସୁଧାବକାଶେ ଜ୍ୟୋତିର୍ମୟଂ ଚନ୍ଦ୍ରକଳାବତଂସଂ भक्तिप्रदानाय कृतावतारं तं सोमनाथं शरणं प्रपद्ये। श्रीशैलशृङ्गे विविधप्रसङ्गे शेषाद्रिशृङ्गेऽपि सदा वसन्तं तमर्जुनं मल्लिकपूर्वमेकं नमामि संसारसमुद्रसेतुम्। अवन्तिकायां विहितावतारं मुक्तिप्रदानाय च सज्जनानाम् अकालमृत्योः परिरक्षणार्थं वन्दे महाकालमहासुरेशम्। कावेरिका नर्मदयोः पवित्रे समागमे सज्जनतारणाय सदैव मान्धातृपुरे वसन्त मोङ्कारमीशं शिवमेकमीढे। पूर्वोत्तरे प्रज्वलिका निधाने सदा वसन्तं तं गिरिजासमेतं सुरासुराधीतपादपद्मं श्रीवैद्यनाथं तमहं नमामि। यामौषधङ्गे नगरे अतिरम्ये विभूषिताङ्गविविधैश्च भोगैः भक्तिमुक्तिप्रदमीशमेकं श्रीनागनाथं शरणं प्रपद्ये। सानन्दमानन्दवने वसन्त मानन्दकन्दं हतपापवृन्दं वाराणसीनाथमनाथनाथं श्रीविश्वनाथं शरणं प्रपद्ये। जोडाकी निशाकिनिका समाजे निसेव्यमानः पसितासनैश्च सदैव भीमादिपदप्रसिद्धं तं शङ्करं भक्तिहितं नमामि। श्रीताम्रपर्णी जलराशिजोगे निबध्य सेतुं निशिबिल्वपत्रैः श्रीरामचन्द्रेण समर्चितं तं रामेश्वराख्यं सततं नमामि। सिंहाद्रिपार्श्वेऽपि तटे रमन्तं गोदावरीतीरपवित्रदेशे जदर्शनात् पातकजातनाश प्रजायते त्र्यम्बकमिडमिने। हिमाद्रिपार्श्वेऽपि तटे रमन्तं सम्पूज्यमानं सततं मुनीन्द्रैः सुरासुरैर्जख्यमहरगादे केदारसंज्ञं शिवमीशमीडे। एलापुरीरम्यशिवालयेऽस्मिन् समुल्लसन्तं त्रिजगद्वरेण्यं वन्दे महोदारतरस्वभावं सदाशिवं तं धिषणेश्वराख्यं
एतानि लिङ्गानि सदैव मर्त्याः प्रातः पठन्त मलमानसाश्च ते पुत्रपौत्रैश्च धनैरुदारैः सत्कीर्तिभाजः सुखिनो भवन्ति इति श्रीमत्शङ्कराचार्यकृतं द्वादशज्योतिर्लिङ्गस्तोत्रं सम्पूर्णम्। सौराष्ट्रदेशे वसुधावकाशे ज्योतिर्मयं चन्द्रकलावतंसं भक्तिप्रदानाय कृतावतारं तं सोमनाथं शरणं प्रपदे। श्रीशैलशृङ्गे विविधप्रसङ्गे शेषाद्रिशृङ्गेऽपि सदा वसन्तं तमर्जुनं मल्लिकपूर्वमेकं नमामि संसारसमुद्रसेतुम्। अवन्तिकायां विहितावतारं मुक्तिप्रदानाय च सज्जनानाम् अकालमृत्योः परिरक्षणार्थं वन्दे महाकालमहासुरेशम्। कावेरिका नर्मदोय पवित्रे समागमे सज्जनतारणाय सदैव मान्धातृपुरे वसन्त मोङ्कारमीशं शिवमेकमीडे। पूर्वोत्तरे प्रचलिकानिधाने सदा वसन्तं तङ्गिरिजासमेतं सुरासुराधीतपादपद्मं श्रीवैद्यनाथं तमहं नमामि। यामौषधङ्गे नगरे अतिरम्ये विभूषिताङ्ग विविधैश्च भोगैः सभक्तिमुक्तिप्रदमीशमेकं श्रीनागनाथं शरणं प्रपदे। सानन्दमानन्दवने वसन्त मानन्दकन्दं हतपापवृन्दं वाराणसीनाथमनाथनाथं श्रीविश्वनाथं शरणं प्रपदे। जोडाकी निशाकिनिका समाजे निसेव्यमानः पिशितासनष्टा सदैव भीमादिपदप्रसिद्धं तं शङ्करं भक्तिहितं नमामि। श्रीताम्रपर्णी जलराशिजोगे निबध्य सेतुं निशिबिल्लपत्रैः श्रीरामचन्द्रेण समर्चितं तं रामेश्वराख्यं सततं नमामि। सिंहाद्रिपार्श्वेऽपि तटे रमन्तं गोदावरीतीरपवित्रदेशे जदर्शनात् पातकजातनाशः प्रजायते त्र्यम्बकमीडमिने। हिमाद्रिपार्श्वेऽपि तटे रमन्तं सम्पूज्यमानं
सुरासुरैर्जख्यमोहरगादैः केदारसंज्ञं शिवमीशमीडे एलापुरीरम्य शिवालयेऽस्मिन् समूल्यसन्तं त्रिजगद्वरेण्यं वन्दे मोहदारतरस्वभावं सदाशिवं तं धिषणेश्वराख्यम् एतानि लिङ्गानि सदैव मर्त्याः प्रातः पठन्तो मळमानसाश्च ते पुत्रपौत्रैश्च धनैरुदारैः सत्कीर्तिभाजः सुखिनो भवन्ति इति श्रीमत्शङ्कराचार्यकृतं 12 ज्योतिर्लिङ्गस्तोत्रं सम्पूर्णम्। सौराष्ट्रदेशे वसुधावकाशे ज्योतिर्मयं चन्द्रकलावतंसं भक्तिप्रदानाय कृतावतारम् तं सोमनाथं शरणं प्रपद्ये श्रीशैलशृङ्गे विविधप्रसङ्गे शेषाद्रिशृङ्गेऽपि सदा वसन्तम् तमर्जुनं मल्लिकपूर्वमेकं नमामि संसारसमुद्रसेतुम् अवन्तिकायां विहितावतारं मुक्तिप्रदानाय च सज्जनानाम् अकालमृत्योः परिरक्षणार्थं वन्दे महाकालमहासुरेशं कावेरिकानमोदयः पवित्रये समागमे सज्जनतारणाय सदैव मां भातृपुरे वसन्त मङ्कारमीशं शिवमेकमीडे पूर्वोत्तरे प्रज्वलिका निधाने सदा वसन्तं तं गिरिजासमेतं सुरासुराधीतपादपद्मं श्रीवैद्यनाथं तमहं नमामि यामौषधङ्गे नगरे अतिरम्ये विभूषिताङ्ग विविधैश्च भोगैः सभक्तिमुक्तिप्रदमीशमेकं श्रीनागनाथं शरणं प्रपद्ये सानन्दमानन्दवने वसन्त मानन्दकन्दं हतपापवृन्दं वाराणसीनाथमनाथनाथं श्रीविश्वनाथं शरणं प्रपद्ये जोडाकी निशाकी निकासमाजे निसेव्यमानः पसितासनिश्च सदैव भीमादिपदप्रसीदं तं शङ्करं भक्तिहितं नमामि श्रीताम्रपर्णी जलराशियोगे निबध्य सेतुं निशिबिल्वपत्रैः श्रीरामचन्द्रेण समर्चितं तं
रामेश्वराख्यं सततं नमामि। सिंहाद्रिपार्श्वे तटे रमन्तं गोदावरीतीरपवित्रदेशे जदर्शनात्मातकजातनाश प्रजायते त्र्यम्बकमीटमिने। हिमाद्रिपार्श्वे तटे रमन्तं सम्पूज्यमानं सततं मुनीन्द्रैः। शूरासुरैर्जख्यमोहरगाधे केदारसंज्ञं शिवमीशमीडे। एलापुरीरम्यशिबालयेऽस्मिन् समुल्लसन्तं त्रिजगद्वरेण्यम्। वन्दे मोहदारतरस्वभावं सदाशिवं धिषणेश्वराख्यम्। एतानि लिङ्गानि सदैव मर्त्याः प्रातः पठन्तो मलमानसाश्च। ते पुत्रपौत्रेश्च धनैरुदारैः सत्कीर्तिभाजः सुखिनो भवन्ति। इति श्रीमत्शङ्कराचार्यकृतं 12 ज्योतिर्लिङ्गस्तोत्रं सम्पूर्णम्। सौराष्ट्रदेशे वसुधावकाशे ज्योतिर्मयं चन्द्रकलावतंसं भक्तिप्रदानाय कृतावतारं तं सोमनाथं शरणं प्रपद्ये। श्रीशैलशृङ्गे विविधप्रसङ्गे शेषाद्रिशृङ्गेऽपि सदा वसन्तं तमर्जुनं मल्लिकपूर्वमेकं नमामि संसारसमुद्रसेतुम्। अवन्तिकायां विहितावतारं मुक्तिप्रदानाय च सज्जनानाम् अकालमृत्योः परिरक्षणार्थं वन्दे महाकालमहासुरेशं। कावेरिकानर्मदयोः पवित्रे समागमे सज्जनतारणाय सदैव मान्धातृपुरे वसन्त मोङ्कारमीशं शिवमेकमीढे। पूर्वोत्तरे प्रज्वलिकानिधाने सदा वसन्तं तं गिरिजासमेतं। सुरासुराधीतपादपद्मं श्रीवैद्यनाथं तमहं नमामि। यामौषधङ्गे नगरे अतिरम्ये विभूषिताङ्गविविधैश्च भोगैः अभक्तिमुक्तिप्रदमीशमेकं श्रीनागनाथं शरणं प्रपद्ये। सानन्दमानन्दवने वसन्त मानन्दकन्दं हतपापवृन्दं वाराणसीनाथमनाथनाथं श्रीविश्वनाथं शरणं प्रपद्ये। जोडाकीनिशाकीनिकासमाजे निसेव्यमानः पसितासनैश्च सदैव भीमादिपदप्रसिद्धं तं शङ्करं भक्तिहितं नमामि। श्रीताम्रपर्णिजलराशिजोगे निबध्य सेतुं निशिबिल्वपत्रैः
श्रीरामचन्द्रेण समर्चितं तं रामेश्वराख्यं सततं नमामि। सिंहाद्रिपार्श्वेऽपि तटे रमन्तं गोदावरीतीरपवित्रदेशे जदर्शनात् पातकजातनाश प्रजायते त्र्यम्बकमिडमिने। हिमाद्रिपार्श्वेऽपि तटे रमन्तं सम्पूज्यमानं सततं मुनीन्द्रैः सुरासुरैर्जख्यमहरगादे केदारसंज्ञं शिवमीशमीडे एलापुरीरम्यशिवालयेऽस्मिन् समुल्लसन्तं त्रिजगद्वरेण्यं वन्दे महोदारतरस्वभावं सदाशिवं तं धिषणेश्वराख्यम्। एतानि लिङ्गानि सदैव मर्त्याः प्रातः पठन्त मलमानसाश्च ते पुत्रपौत्रैश्च धनैरुदारैः सत्कीर्तिभाजः सुखिनो भवन्ति। इति श्रीमत्शङ्कराचार्यकृतं द्वादशज्योतिर्लिङ्गस्तोत्रं सम्पूर्णम्। द्वादशज्योतिर्लिङ्गस्तोत्रम्। सौराष्ट्रदेशे वसुधावकाशे ज्योतिर्मयं चन्द्रकलावतंसं भक्तिप्रदानाय कृतावतारं तं सोमनाथं शरणं प्रपदे। श्रीशैलशृङ्गे विविधप्रसङ्गे शेषाद्रिशृङ्गेऽपि सदा वसन्तं तमर्जुनं मल्लिकपूर्वमेकं नमामि संसारसमुद्रसेतुम्। अवन्तिकायां विहितावतारं मुक्तिप्रदानाय च सज्जनानाम् अकालमृत्योः परिरक्षणार्थं वन्दे महाकालमहासुरेशम्। कावेरिका नर्मदोय पवित्रे समागमे सज्जनतारणाय सदैव मान्धातृपुरे वसन्त मङ्कारमीशं शिवमेकमीडे। पूर्वोत्तरे प्रजलिका निधाने सदा वसन्तं तं गिरिजासमेतं सुरासुराधीतपादपद्मं श्रीवैद्यनाथं तमहं नमामि। यामौषधाङ्गे नगरे अतिरम्ये विभूषिताङ्ग विविधैश्च भोगैः सभक्तिमुक्तिप्रदमीशमेकं श्रीनागनाथं शरणं प्रपदे। सानन्दमानन्दवने वसन्त मानन्दकन्दं हतपापवृन्दं वाराणसीनाथमनाथनाथं श्रीविश्वनाथं शरणं प्रपदे। जोडाकी निशाकिनिका समाजे निसेव्यमानः पिशितासनैश्च
सदैव भीमादिपदप्रसिद्धं तं शङ्करं भक्तिहितं नमामि। श्रीताम्रपर्णी जलराशियोगे निबध्य सेतुं निशिबिल्लपत्रैः श्रीरामचन्द्रेण समर्चितं तं रामेश्वराख्यं सततं नमामि। सिंहाद्रिपार्श्वे तटे रमन्तं गोदावरीतीरपवित्रदेशे जदर्शनात् पातकजातनाशः प्रजायते त्र्यम्बकमीडमिने। हिमाद्रिपार्श्वे तटे रमन्तं सम्पूज्यमानं सततं मुनीन्द्रैः सुरासुरैर्जख्यमोहरगादैः केदारसंज्ञं शिवमीशमीडे। एलापुरीरम्यशिवालयेऽस्मिन् समूल्यसन्तं त्रिजगद्वरेण्यं वन्दे मोहदारतरस्वभावं सदाशिवं तं धिषणेश्वराख्यम्। एतानि लिङ्गानि सदैव मर्त्याः प्रातः पठन्तो मलमानसाश्च ते पुत्रपौत्रैश्च धनैरुदारैः सत्कीर्तिभाजः सुखिनो भवन्ति। इति श्रीमत्शङ्कराचार्यकृतं 12 ज्योतिर्लिङ्गस्तोत्रं सम्पूर्णम्। 12 ज्योतिर्लिङ्गस्तोत्रम्। सौराष्ट्रदेशे वसुधावकाशे ज्योतिर्मयं चन्द्रकलावतंसं भक्तिप्रदानाय कृतावतारं तं सोमनाथं शरणं प्रपद्ये। श्रीशैलशृङ्गे विविधप्रसङ्गे शेषाद्रिशृङ्गेऽपि सदा वसन्तं तमर्जुनं मल्लिकपूर्वमेकं नमामि संसारसमुद्रसेतुम्। अवन्तिकायां विहितावतारं मुक्तिप्रदानाय च सज्जनानाम् अकालमृत्युपरिरक्षणार्थं वन्दे महाकालमहासुरेशम्। कावेरिकानमोदयः पवित्रये समागमे सज्जनतारणाय सदैव मान्धातृपुरे वसन्त मङ्कारमीशं शिवमेकमीडे। पूर्वोत्तरे प्रज्वलिका निधाने सदा वसन्तं तं गिरिजासमेतं सुरासुराधीतपादपद्मं श्रीवैद्यनाथं तमहं नमामि। यामौषधङ्गे नगरे अतिरम्ये विभूषिताङ्ग विविधैश्च भोगैः
सभक्तिमुक्तिप्रदमीशमेकम् श्रीनागनाथं शरणं प्रपद्ये सानन्दमानन्दवने वसन्त मानन्दकन्दं हतपापवृन्दम् वाराणसीनाथमनाथनाथं श्रीविश्वनाथं शरणं प्रपद्ये जोडाकी निशाकी निकासमाजे निसेव्यमानः पसितासनिश्च सदैव भीमादिपदप्रसिद्धं तं शङ्करं भक्तिहितं नमामि श्रीताम्रपर्णी जलराशियोगे निबध्य सेतुं निशिबिल्वपत्रैः श्रीरामचन्द्रेण समर्चितं तं रामेश्वराख्यं सततं नमामि सिंहाद्रिपार्श्वे तटे रमन्तं गोदावरीतीरपवित्रदेशे जदर्शनात्मातकजातनाश प्रजायते त्र्यम्बकमीटमिने हिमाद्रिपार्श्वे तटे रमन्तं सम्पूज्यमानं सततं मुनीन्द्रैः शूरासुरैर्जख्यमोहरगाधे केदारसंज्ञं शिवमीशमीडे एलापुरीरम्यशिबालयेऽस्मिन् समुल्लसन्तं त्रिजगद्वरेण्यं वन्दे मोहदारतरस्वभावं सदाशिवं तं धिषणेश्वराख्यम् एतानि लिङ्गानि सदैव मर्त्याः प्रातः पठन्तो मलमानसाश्च ते पुत्रपौत्रेश्च धनैरुदरैः सत्कीर्तिभाजः सुखिनो भवन्ति इति श्रीमद्शङ्कराचार्यकृतं 12 ज्योतिर्लिङ्गस्तोत्रं सम्पूर्णम्।